अस्मद्गुरुभ्यो नमः परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। वामे यस्य श्रीश्चयस्यास्ति वक्षसि वृन्दावनविहारं श्रीकृष्णं प्रतिचिन्तये। वर्णिवेशरमणीयदर्शनं मन्दारविलासम् पूजितं सुरनरोत्तमे मुदा धर्मनन्दनां विचिन्तये। जाग्रत्स्वप्न सुषुप्तिविचयक्षोभस्य योगास्पदम् यस्मिन् तस्मैर्व्ययं सुरग्राय प्रपञ्चोऽखिलः यस्मिन्नवायलायुधये भेदो न सन्दृश्यते सोऽयं ज्ञानघनश्च कैवल्यतेजोमयः यश्चैतन्यघनस्वरेव गुणैरावेष्टितः संविशन् नानारूपविभेदवेषरचनास्तद्वासनामोहितः बाह्यस्वाप्नमृतकाव्यवन्दलीनः सुषुप्तोपनिषत् कालेनात्मन्यापि विकुण्ठयते कश्चित् तुरीयास्ति। माण्डूक्योपनिषदि क्रमप्राप्तः तृतीयो मंत्रः द्वितीयखण्डस्थः। तत्र स्वप्नावस्थायाः निरूपणं। यो हि तृतीयः पादः इत्येवं रूपेण उच्यते। यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत् सुषुप्तम्। सुषुप्तस्थान एकीभूतः प्रज्ञानघन एव आनन्दमयः आनन्दभुक् चेतोमुखः प्राज्ञः तृतीयः पादः। स्वप्नस्थानः न सुषुप्तस्थानः। स्वप्नस्थानः द्वितीयः पादः, जाग्रत्स्थानः प्रथमः पादः। अयं तृतीयः पादः। तृतीये पादे नाम तृतीयायाम् अवस्थायां तत्र सुषुप्त्यवस्थायां न कञ्चन स्वप्नं पश्यति न कञ्चन कामं कामयते। कमपि स्वप्नं तत्र न पश्यति। सुषुप्त्यवस्थायां कामनापि न भवति। तदानीम् इच्छया कुत्रापि प्रवृत्त्यादिकमपि प्रवृत्तेः कारणं तु इच्छा भवेत्। इच्छा एव न भवति। तदानीं न कञ्चन कामं कामयते। स्वप्नावस्थायां कामयते, अतः प्रयत्नं करोति, गच्छति, अवाप्नोति। अत्र तु न प्रवृत्तिः, यतोहि कामना नास्ति, इच्छा नास्ति। तदानीं तस्यां सुषुप्त्यवस्थायां दीर्घनिद्रायां पूर्णनिद्रायां प्रविष्टः, अतः स्वप्नादपि बहिर्गतः। अतः स्वप्नमपि न पश्यति। जागृतावस्थायां कामयते, प्रवर्तते, स्वप्नावस्थायां पश्यति इत्येतदपि न भवति। स्वप्नावस्थायां यत् पश्यति तदपि एतदवस्थायां न भवति, नाम सुषुप्त्यवस्थायां न भवति। तदेव सुषुप्तं सुषुप्तस्थाने एकीभूतः। तदानीम् एकत्वमापन्नः सः एकाकी भवति।
परमपुरुषेण सह परमात्मना सह अंतर्निहितेन अंतर्यामिना तेन सह ऐक्यं प्राप्नोति, भिन्न एव न भवति। एतस्मात् प्रपञ्चाद्वा प्रपञ्चगताद् वस्तुभ्यः वा शरीराद्वा भिन्न अवस्थामेव न प्राप्नोति। एकीभूतः भवति, ज्ञानेन सह एकीभूतः। केवलं प्रज्ञानघनः ज्ञानस्वरूपः अवतिष्ठते, तस्मिन् किमपि ज्ञानं नास्ति। सः स्वतः आत्मा जीवः ज्ञानस्वरूपः स्वस्वरूपेण अवतिष्ठते, तस्मिन् किमपि ज्ञानं न उत्पद्यते। अतः प्रज्ञानघनः घनरूपेण भवति। यथा शर्कराघनः लवणघनः तथा अयं ज्ञानघनः भवति सुषुप्त्यवस्थायां। तस्मिन् किमपि अन्यज्ञानं नास्ति, इच्छा नास्ति, प्रवृत्तिर्नास्ति, न किमपि पश्यति। अतः ज्ञानस्वरूपः ज्ञानघन। यथा घनशब्दस्य प्रयोगस्य एतत् प्रयोजनं। ज्ञानघनः शर्कराघनः लवणघनः। शर्कराघनः इति चेत् किं भवति तत्र? उपरिष्टात् अधस्तात् बहिस्तात् पार्श्वतः पुरतः पश्चात्तः सर्वतः अपि शर्करा एव, मधुरमेव, माधुर्यमेव, अन्यत् किमपि। अन्तः अपि शर्करा, बहिरपि शर्करा। एवम् इदानीं एषः जीवः सुषुप्त्यवस्थायां कोऽपि विषयः नास्ति, किमपि न जानाति, किमपि न पश्यति। अतः ज्ञानस्वरूपरूपेण भवति, प्रज्ञानघनरूपेण भवति। अन्तः बहिस्तात् पुरस्तात् अधस्तात् पार्श्वतः उभयतः सर्वतः अपि केवलं ज्ञानमेव स्वस्वरूपेण अवतिष्ठते। प्रज्ञानघनः तदानीं सः सुषुप्तस्थानः तत्र एकीभूतः सः। तत्र ज्ञानं किं रूपम् इति चेत् आनन्दरूपं ज्ञानम्। आनन्दरूपमिति चेत् आनन्दमयः। आनन्दमयः इति चेत् आनन्दं विना अन्यत् किमपि नास्ति, प्रभूतः आनन्दः। आनन्दो मोदः प्रमोदः इति खलु उपनिषद् वदति। एतस्य कृते तदानीम् आनंद ही आनंद है, जोश में रहते हैं, उसके सिवा और कुछ है ही नहीं। मयट् प्रयोगः तत्र प्रभूतम् अधिकम् आधिक्ये मयट् आनन्दमयः। प्रभूत आनन्देनैव भवति, किमपि अन्यत् किमपि नास्ति खलु। अतः प्रज्ञानघनः इति कथनवेलायामपि बहुत्र उपनिषत्सु यथा प्रज्ञानघनः इत्युच्यते तथा आनन्दघनः इत्येवं रूपेणापि प्रयोगः क्रियते। आनन्दघनः यथा प्रज्ञानघनः तथा आनन्दघनः आनन्दमयः। भोजनं किमपि अस्ति चेत् वा भोगः अस्ति वा अनुभवः अस्ति वा चेत् अनुभवोऽपि आनन्दः एव, अन्यः कोऽपि नास्ति। इच्छा नास्ति, कामना नास्ति, किमपि इच्छा कामना इत्यादि आयाति चेत् किं विषयिका इच्छा, किं विषयिका प्रवृत्तिः इत्यादि भवति। अतः भोगोऽपि आनन्दः एव, आनन्दस्यैव भोगः। कुछ लोगों को इतना इतना ऐश्वर्य मिल जाता है, वो जोश में रह जाते हैं, उसको और कुछ मालूम ही नहीं होता। आनंद आनंद भोगोऽपि तस्यैव आनन्दस्यैव भोगः, अन्यत् किमपि नास्ति। तस्य आनन्दस्य प्रतिस्पंदमपि कर्तुं न शक्नोति, तथा भवति। इतना आनंद में आ जाते हैं।
साधुओं, संतों, महांतों, उपासकों भगवान का अनुभव में रह जाते तो इतना आनंद में हो जाते हैं, वो बोल भी नहीं पाते। वागपि तत्र न निस्सरति वाचाम अगोचरः अयम् आनन्दः वदति चेत् तदानीम् आनन्दो गतः। अतः भोगोऽपि आनन्दस्य आनन्दमयः अथवा अतः भोगोऽपि आनन्दस्यैव। अतः आनन्दभुक् आनन्दभुक् सः तस्य किमपि मुखमस्ति वा इति चेत् चैतन्यमेव मुखं, ज्ञानमेव मुखम्, अन्यत् किमपि नास्ति। चेतोमुखः प्राज्ञः अयम् आत्मा। कदा? सुषुप्त्यवस्थायाम्। एवं रूपेण विद्यमानः अयम् अवस्थाविशेषः। तृतीयः पादः पूर्वस्मात् अवस्थाद्वयादपि अत्यन्तम् उत्कृष्टः अवस्थाविशेषः अयम्। यत् मोक्षावस्थायां वयं प्राप्नुमः इत्येवं रूपेण प्राप्तुं शक्नुमः इत्येवं रूपेण च शास्त्रादिकम् उपपादयति, तदनुगुणं वयं प्रवृत्तिमपि कुर्मः, उपासनमपि कुर्मः। तत्तादृशः अनुभवः अस्मत्कृते प्रत्यहमपि भवति सुषुप्त्यवस्थायां। जो जान लेगा, समझ लेगा, वो जान सकता है अथवा समझ भी सकता है। येन न ज्ञातव्यं तत्कृते अनुभवोऽपि न भवति। अतः तत्तादृशोऽयम् अनुभव अवस्थाविशेषः तदुपपादयति। तत्र भाष्यं सुबोधिनी तदेव खलु अस्मत्कृते। यत् स्थानं जागरितस्य यच्च स्वप्नस्य तस्मादुभयस्मात् सुषुप्तिस्थानस्य विशेषं ज्ञापयन् सुषुप्तिस्थानम् आदौ आह। गहनञ्च एतत् स्थानम्। जागरितस्य यत् स्थानं स्वप्नस्य यत् स्थानं वर्तते तस्मादपि इदं स्थानम् अत्यन्तम् उत्कृष्टम्। तस्मात् उभयस्मादपि स्थानात् एतस्य भेदं वदति। उभयस्मात् अस्य स्थानस्य विशेषं ज्ञापयति। को विशेषः? यत्र सुप्तो यत्र यस्याम् अवस्थायां सुषुप्त्यवस्थायां सुप्तः स्वापङ्गतः, स्वप्नावस्थायामपि सुप्तः, परन्तु तृतीय अवस्थायां वयं सुप्तः, सुषुप्त्यवस्थायां सुप्तः अयं न कञ्चन स्वप्नं पश्यति, न कञ्चन कामं कामयति। जागृतावस्थायां कामना भवति, सुषुप्त्यवस्थायां स्वप्नं पश्यति, परन्तु अत्र उभयस्मात् भिन्नः कः? न पश्यति न कामयते। अतः पूर्वोक्तात् अवस्थाद्वयात् अस्मिन् भेदमेव आदौ उपपादयति। न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति। अतः इदं गहनं स्थानम्, इदम् अत्यन्तं गहनं गभीरम् अन्तर्निहितं स्थानम्। एतस्य बोधः अपि एकदृष्ट्या शक्यः नास्ति। ये कैसे हो सकता है?
वो तो अवस्था ही नहीं है, इसे समझ में आ जाता है ही। परंतु तदानीं एतदुभयमपि न भवति, न कामना नापि दर्शनम्। श्रूयते च अन्यत्र किमिति तद्यथा हिरण्यनिधिमक्षेत्रज्ञा उपर्युपरि सञ्चरन्तोऽपि न विन्दन्ति अनृतेन हि प्रत्यूढाः। ये अवस्था क्यों इतना गहन है, उसका गहनता समझना है तो हमें और एक उपनिषद में इस विषय का उपादान को हमको देखना है। छांदोग्य उपनिषद में बोलते हैं ये कैसे है, यथा हिरण्य, यतोहि परम ब्रह्म परमात्मा अंतर्यामी रूपेण हृदय गुहायाम अत्रैव अंगुष्ठमात्र पुरुषः ज्योतिरिव धूमकः इत्याद्युक्तरीत्या विराजते। सः विराजते इत्यपि वयमपि अनुभवामः, यतोहि स एव अस्मान् चालयति, नियमयति, प्रेरयति, नोदयति, कारयति, अनुभावयति। जानीमः तथापि तम अवगन्तुं प्रवृत्तिं न कुर्मः। तम अवगन्तुं वयं प्रवृत्ताः न भवामः। क्यों, कैसे? ये तो सोने का भंडार है, सोने का भंडार है। जैसा हमारे घर में ही, अंदर ही, यहाँ ही हम 100 साल से निवास करते हैं, इसके नीचे भंडारा बड़ा है, बहुत बहुत गढ़ाओं में, उसके ऊपर ही चलते हैं, उसके ऊपर भी खाते हैं, उसके ऊपर ही सोते हैं, उसके ऊपर ही जो कुछ नहीं करना वो भी करते हैं, जो कुछ करना वो भी करते हैं, सब यहाँ ही चलता है। परंतु उसका प्राप्ति उनका नहीं होगा। जन्म जन्मांतर तक शायद 2-3 पीढ़ी तक भी दारिद्र्य का भी अनुभव किया होगा, कुछ खाने का भी नहीं, सोने के ऊपर बैठ के खाने का नहीं। देखो क्यों? अज्ञान। अत्र वर्तते तदन्तः वर्तते इति अहम न जानामि स्म। अंततो गत्वा अहम मदीयं दारिद्र्यम् असहन् इदं गृहमपि पूर्णरूपेण विक्रयणमपि कृत्वा निर्गच्छामि। परन्तु नूतनः आगच्छति, एतद् गृहम् अत्यन्तं प्राचीनम्, अतः शीघ्रं नूतनमेव अत्र निर्मातव्यम् इति चिन्तयति, निष्कासयति। परन्तु सः धनाढ्यः भवति। यः पश्यति तत्कृते तद् उपलब्धिः, यः न पश्यति तत्कृते दरिद्रस्य गृहे स्वर्णभण्डार इव किमपि कार्याय न। बहूनाम् अस्माकं सर्वेषाम् अन्तर्यामिरूपेण सः हिरण्यनिधिरूपेण त्रिपाद्विभूतिरूपः सः परमपुरुषः ऐश्वर्यस्वरूपः अत्र निवसति। परन्तु वयं न ज्ञातुं प्रवृत्ताः अपि भवेम, न जानीमः, अतः नानुभोक्तुं शक्नुमः। वदामः चेदपि एतस्मिन् तावत् सीरियसनेस न भवति। वो तो कुछ वेदांत बोलता है, हमें उसमें कुछ लेना देना है नहीं, ऐसा ही लगता है। परंतु वस्तुस्थित्या येषां कृते तदेव ऐश्वर्यं, तदेव स्वर्णनाणकं, तदेव विभूति निधि रूपेण विद्यमानमिति
विजानाति अवगच्छति स एव तम् अनुभोक्तुमर्हति। अतः इदम् अत्यन्तं गहनं। गहनञ्च एतत् स्थानं। यथा हिरण्यनिधिरूपेण विद्यमानम् अन्तर्विद्यमानं स्थानम् अतिगहनम् अतिरहस्यम् अतिगुप्तं न ज्ञातमासीत्। यः भाग्यशाली तत्कृते एव तत् प्राप्तं भवति। यः भाग्यशाली स एव सकलगुणसम्पन्नः वैराग्यादिगुणभूषणैः भूषितः तत्तादृशम् अन्तर्यामिणं परमपुरुषं परमात्मानं यथा सर्वेषु वर्तते तद्वत् स्वस्मिन्नेव विराजमानं तम् अन्तर्यामिणं भगवन्तम् अवगत्य उपास्य अधिगच्छति प्राप्नोति अन्यथा। अतः एतद् गहनमिदम् इदं स्थानं विशदयति च अनुपदम् एष सर्वेश्वरः इत्यादिना। अग्रे विशदयति विस्तारं करोति निरूपयति। अनुपदमेव अग्रिमे मन्त्रे एव किमिति एष सर्वेश्वरः एष भूताधिपतिः एष सर्वज्ञः एषोऽन्तर्यामी एष योनिः भूतानां प्रभवाप्ययौ हि भूतानाम्। अनुपदमेव एतदनन्तरमेव शीघ्रमेव तदैश्वर्यं कीदृशमिति अग्रे उपपादयति। तत्तादृशमिदं गरिमायुक्तम् अत्यन्तं गहनम् ऐश्वर्यम् अत्रैव विद्यमानं यथा हिरण्यनिधिः तथा विद्यमानमिदं। साक्षात् हिरण्यनिधिः एव खलु सः परमपुरुषः अपि तादृशः एव। हिरण्यश्मश्रुः हिरण्यकेशाः आप्रणखात् सर्व एव सुवर्णः। परमपुरुषः कथमस्ति इति चेत् सः हिरण्यस्वरूपः। सोने का मूर्ति है वो। सोने का मूर्ति है। आप्रणखात् सर्व एव सुवर्णः। केशाः अपि सुवर्णः। मूंछ वो भी सोने का। तद्विना अन्यत् किमपि न भवति। तत्तादृशरूपेण परमशोभाविशिष्टः सुन्दरः कमनीयविग्रहः सः परमपुरुषः परमात्मा। तदीयम् इदं स्थानं गहनं स्थानं तत् स्थाने एषः तिष्ठति। कदा सुषुप्त्यवस्थायाम् अवस्थितो भवति एकीभवति तमेव अनुभवति। तं विना अन्यत् किमपि न अनुभवति। अन्यत् किमपि न अनुभवति अनुभोक्तुमपि न शक्नोति। तादृशी इयमवस्था। अतः वदति तत्र यत्र अनुपदमेव सर्वेश्वरः इत्यादिना यत्र परमात्मन्यन्तर्यामिणि सुप्तः यत्र सुप्तः यत्र अन्तर्यामिणि सुप्तः परमपुरुषे सुप्तः अन्तः प्रविष्टः शास्ता जनानाम् इत्येवं रूपेण विद्यमाने परमपुरुषे लीनः। यथा योग अवस्था में रहने वाले उपासकों परमपुरुष में लीन होते हैं, वैसा हम भी सामान्य लोग भी जो ध्यान उपासना जी जानते भी नहीं हैं, वो भी हर रोज जानते अनजानते भी अपना अंतर्यामी परम पुरुष में परमात्मा में लीन होगा ही होगा। लीन नहीं होगा तो उनको नींद बिगड़ा तो वो अस्त व्यस्त हो जाएगा। नींद और कुछ नहीं है, परमात्मा की लीनता। आराम स्पष्ट है वो।
आराम मिलना है तो उनके पास ही, और कहाँ भी नहीं। हर रोज हम अनुभव करते हैं। जो अधिकाद अधिकम निद्रां करोति यह सह अत्यंतम आनंदेन विद्यमान। सत्यम। जागृत अवस्थायाः कृते तस्य किमपि कार्यं नास्ति। संसार में उसका कुछ नहीं होगा, साधना नहीं कर पाएंगे संसार में कुछ, अध्यात्म साधना हो जाएगी। यत्र सुप्तो न कंचन कामं कामयते, परमात्मनि अंतर्यामिनी सुप्तः न कश्चन रूपादि कामं कामयते। मुझे वो देखना, ये देखना, ये खाना, वो खाना, ये सूंघना, वो सूंघना, तदपि ना। देखो, ज्यादा सोने वाले को कुछ बाहर का कुछ नहीं चाहिए, उसको भोजन भी त्याग लेते। सोने का मिल रहा है तो भोजनमपि परित्यजति। मास्तु अद्य अनन्तरं पश्यामः। पुनः सायं न, यद् निद्रा प्राप्ता भवति चेत् तदलं तदेव भोजनमिव। सत्यं, भगवत् सम्बन्धेनैव भोजनस्य रसम् अनुभवन्ति। योगिनः अपि एवमेव खलु। योगिनः अपि बाह्यं रसादिकं किमपि न कामयन्ते, भगवत् सम्बन्धमेव कामयन्ते, तस्मिन्नेव लीनाः भवन्ति। जो भगवान का सेवक लोग मंदिर में पुजारी हो, भगवान में लीन हो गए तो उसको भोजन गीजन कुछ नहीं चाहिए। उसमें आएंगे तो ये नहीं हो पाएगा, क्योंकि उसको पता है रसादी भोग में गया तो वो उस अपना काम करवाएगा, इसको सुला देगा, भगवान का सेवा नहीं कर पाएंगे। अतः तदेव रसरूपेण, तदेव आनंद रूपेण, तदेव भोग रूपेण, तदेव रूप रस गंध स्पर्शादि रूपेण अनुभवन् सः तस्मिन् लीनो भवति। यथा योगी भक्तः तथा अयं यत्र प्रत्यहं सुप्तः भवति तदानीं तत्र न कंचन कामं कामयते, न कंचन स्वप्नं पश्यति। तत् द्वितीयं किमपि सुषुप्तिस्थानं, तत् अद्वितीयं, द्वितीयं न, तत् अद्वितीयं, एतादृशं स्थानम् अन्यत् किमपि नास्ति। सत्यं खलु? निद्रारूपं स्थानं, सुषुप्तिस्थानं, तत्तादृशमन्यत् स्थानमस्ति वा? कदापि न भवति। उससे कोई उठा दिए तो इतना क्रोधित हो जाते हैं। कभी तो आजू बाजू वाले को इतना गहन निंदर में थे, उठा दिए तो मार भी देते। ओ बचपन का अवस्था में तो बच्चे को ये होता है, मारिए, मम्मी उठाई तो उसको भी मार खाना पड़ता है। वो माता जी को भी नहीं देखे। बाद में विवेक आते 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 तो धीरे धीरे वो बदलेगा, परंतु सा अवस्था तादृशी। केचन तु इदानीमपि एवमेव भवन्ति। तस्मिन् सुषुप्ते स्थानविशेषे संगतः अयं, सुषुप्तस्थानविशेषे संगतः, सम्यक् गतः, सुषुप्तस्थानविषये सम्यक् गतः, लीनः, संगतः अयं प्रत्यगात्मा तदानीम् एकीभूतः, एकम्, एकत्वं प्राप्तवान्। तस्मिन् परमात्मनि एकीभूतः। वो परमात्मनि एक, परमात्मा को जानते हुए अनजानते हुए भी वो एक हो जाता है। उसमें किसी को भेद ही नहीं, नीचोच्च भाव नहीं है, दारिद्र्य श्रीमान वो भाव भी नहीं है, ब्राह्मण है, क्षत्रिय है, वैश्य है, वही एकी भवन्ति इत्यपि न, प्राणिनः अपि एकी भवन्ति, तेपि आत्मानः एव खलु। एकीभूतः न कंचन कामं कामयते, महान्मयि अद्वितीयम् इदम् एकम्,
जाग्रदवस्थापेक्षया भिन्नं स्वप्नावस्थापेक्षया भिन्नम् एतादृशम् अवस्थास्थानम् अन्यत् किमपि नास्ति। अतः इदं द्वितीयं स्थानं तृतीयं स्थानं तत्तादृशं स्थानम् इदं सुषुप्तस्थानं सुषुप्तिस्थानं। तस्मिन् सुषुप्ते स्थानविशेषे सङ्गतः अयं सुषुप्तस्थानः प्रत्यगात्मा तदानीम् एकीभूतः स्वकीयम् इन्द्रियमपि न जानाति, कर्मेन्द्रियं न जानाति, चक्षुर्ज्ञानेन्द्रियं न जानाति, मनः अपि न अवगच्छति। अहं मनसा तत्र एकीभूतः इत्यपि न अवगन्तुं पारयति। एकीभूतः अपगतचक्षुराद्युपकरणः स्वयम् एकीभूतः। अपगतचक्षुराद्यपकरणः उपकरणः चक्षुरादि उपकरणमपि गतं। अहं चक्षुषा एव अनुभवामि, घ्राणेनैव आघ्राणं करोमि, तदपि न। आघ्राणमपि नास्ति, दर्शनमपि नास्ति, किमपि नास्ति। तथा सः ज्ञानस्वरूपः, ज्ञानस्वरूपे परमात्मनि सः एकीभूतः। अतः प्रज्ञानघनः अयं। समझ में आ रहा है? ये समझ में नहीं आएगा ऐसा कैसे हो सकता है? हाँ, सुषुप्ति का अवस्था का विशेष है। हमारा सबके लिए अत्यंत चाहने का अवस्था है। कदाचित वर्गे भी वयं तत्स्थानं प्राप्नुमः, स्वाध्याय अवस्थायामपि। एवं अपगत चक्षुराद्युपकरणः स्वयं एकीभूतः। यद्वा एकीभूतः सुषुप्तस्थानभूतेन परमात्मना सह अविभागं प्राप्तः। एकीभूतः इति चेत् कोऽर्थः? ऐक्यं प्राप्तवान्। विभक्तस्वात्मस्वरूपं नास्ति, अविभागं, विभाग अभावः। परमात्मना सह एकीभूतः, आत्मरूपेण विद्यमानः। परमात्मा जीवात्मा इति आत्मद्वयम् इत्येवं रूपेणापि नास्ति, अविभागं प्राप्तः एषः एकीभूतः। सुषुप्तस्थाने इति सप्तम्यन्तं वा एकीभूतः इत्यनेन अन्वेति। सुषुप्तस्थानः इत्यस्ति खलु, तत्र सुषुप्तस्थान एकीभूतः इत्यस्ति। एकीभूतः इति एकारः अस्ति स्वरम्, अतः सुषुप्तस्थानः विसर्गः लोपः, विसर्गलोपः, अतः विषुप्तस्थानः एकीभूतः इति। अथवा सन्धिदृष्ट्या सुषुप्तस्थाने एकीभूतः इत्यपि भवितुमर्हति। सुषुप्तस्थाने सुषुप्त्यवस्थायाम् ऐक्यं प्राप्तः, परमात्मना सह ऐक्यं प्राप्तः इत्येवं रूपेणापि अर्थम् उपादाय उपपादयितुं शक्नुमः इत्यनेन अन्वेति। तदानीं प्रज्ञानघनः अयं, प्रज्ञानघन एव तदा। तदानीं सप्ताङ्गः नास्ति, पूर्वं प्रोक्तं खलु, स्वप्नावस्थायामपि सप्ताङ्गः, एवञ्च जागृतावस्थायामपि सप्ताङ्गः। नाम इन्द्रियादिना एव पश्यति, ज्ञानं प्राप्नोति। इदानीम् इन्द्रियादिकं किमपि कार्याय न भवति। हमें मोक्ष अवस्था में आनंद घन रूप में होते हुए भगवान का अनुभव करते समय ये इंद्रियादियों कुछ काम में नहीं आएगा। वहाँ तो दिव्य इंद्रियादि का अपेक्षा होती है। भगवान का अनुभूति, सेवा इत्यादि करना है तो उसका अनुभव हमें यहाँ ही दे देते हैं। देखो, आप यहाँ सुषुप्ति अवस्था में जाते हो, उस समय में आपका इंद्रिय कहीं काम का नहीं है। ऐसा ही मोक्षावस्था में ये भौतिक इंद्रियों से कुछ काम होने वाला नहीं है। तो हमें ये समझना है कि समझने वालों को, विद्वानों को, शिक्षण प्राप्त करने वालों को हमारा जो निद्रा है, सुषुप्ति है, वो भी एक शिक्षा का स्थान है, अध्यात्म का स्थान है। उसमें भी हम अध्यात्म का अनुभव करते करते, परीक्षा करते करते उस अवस्था का भी विज्ञान क्या है समझ पाए। अतः तद्दर्शयन्ति ऋषयः अस्मत्कृते।
चिन्तनप्रक्रियाम् अस्मासु एते पूर्णरूपेण बीजम् अंकुरयन्ति बीजावापं कुर्वन्तः अंकुरपर्यन्तमपि नयन्ति आयते पंचैक्य सुषुप्तस्थाने एकीभूतः अतः न सप्ताङ्गः न एकोनविंशतिमुखः अपेत समस्त अभिमानतया तदानीं तेषां सप्त सताम् अपि अंगांगी भाव मुख अंगांगी भाव मुखमुखी भाव अपगमात् तदानीं ये सन्ति इन्द्रियाणि वर्तन्ते नष्टानि वा यतोहि पुनः सुषुप्तितः बहिरागच्छामि चेत् तानि इन्द्रियाण्येव मत्कृते अनुभवकारणानि सामग्रीरूपाणि भवन्ति न नष्टानि तथापि एतानि तदानीं कार्याय न भवन्ति नाम अङ्गाङ्गिभावं न प्राप्नुवन्ति एतन्मुखेनैव सः पश्यति एतन्मुखेनैव सः करोति एतन्मुखेनैव शृणोति इत्यपि न अतः मुखमुखी भावोऽपि न भवति अतः सः तदानीं किं घनः प्रज्ञानघनः न सप्ताङ्कः न एकोनविंशतिमुखः अपि तु प्रज्ञानघनः एव अपेत समस्त अभिमानतया तदानीं सताम् अपि अंगांगी भावं मुखमुखी भाव अपगमात् औपाधिक अभिमानलक्षण विरोध्यपगमेन स्वाभाविक आनंदस्य आविर्भावात् स्वयं आनंदमयः स्पष्ट है अभिमानं नास्ति अभिमानं किमर्थं नास्ति इति चेत् सः स्वयमपि न जानाति किमपि स्वामपि परित्यज्यैव तत्र लीनो भवति स्वयं ऐक्यं प्राप्नोति तेन सह अतः अभिमानलक्षणविरोधि अपगमेन अभिमानमस्ति चेत् तदानीमेव आनन्दे कदाचित् भेदादिकमपि भवति तदपि न च अतः तदानीं केवलम् आनन्दस्यैव आविर्भावः अतः स्वयं तदानीम् आत्मा आनन्दमयः आनन्दप्रचुरः अत एव आनन्दभुक् आनन्दैकभुक् स्पष्टम् आनन्दम् एकमेव भुङ्क्ते अनुभवति किं तदस्य मुखमिति चेत् एव चेत एव अस्य मुखं तदानीं मुखं किमपि अस्ति वा इति चेत् यतोहि तत्र एकोनविंशतिमुखः इत्युक्तं खलु इति चेत् ज्ञानमेव मुखं यतोहि सर्वतः अपि ज्ञानमेव ज्ञानघनः मुखमपि ज्ञानमेव अन्यत् किमपि नास्ति तत्र ज्ञानमेव मुखं चेतो न इह अहङ्कारिकं चेतः किन्तु चेतः अत्र अहङ्कारिकं नास्ति अहङ्काररूपं चेतनं न वदति अत्र चैतन्यमेव चेतः इत्युच्यते चेतः इति चित्तम् इत्यर्थे उच्यमानं न अत्र अहङ्कारिकम् अहङ्कारात् उत्पद्यमानं तन्नास्ति अपि तु एतत् चेतः इति चेत् अत्र तु चैतन्यमेव स्वयं प्रकाशचैतन्यमुखः इति यावत् सायं स्वप्रकाशरूपेण भवति चैतन्यमुखः एव भवति अतः अयं प्राज्ञः तृतीयः पादः यद्यपि प्राज्ञेन आत्मना सम्परिष्वक्तः प्राज्ञेन आत्मना अन्वारूढः इति तत्र प्राज्ञशब्दः परमात्मनि सुषुप्तिस्थाने प्रसिद्धः अयं शब्दः बहुत्र प्रसिद्धः अपि बृहदारण्यके स्थलद्वयेपि विद्यमानं वर्तते प्राज्ञेन आत्मना अन्वारूढः एषः आत्मा प्रज्ञाभावेनैव विद्यमानः इत्यर्थः ज्ञाते परमात्मनि सुषुप्तिस्थाने प्रसिद्धः सुषुप्तिस्थाने इति चेत् परमात्मनि अन्वारूढः इत्यर्थः अथापि सुषुप्तौ तेन सह एकीभावात् अपेतनामरूपः एकीभावः तत्र तदानीं न नाम न रूपं नामरूपविभाग अनर्ह अवस्थायां भवति यथा सूक्ष्मावस्थायां भवति स्वयं न जानाति चेत् मम नाम किं तदानीं न मदीयं रूपं किं तदपि न अतः अपेतनामरूपः तदानीं तन्नाम्ना एव व्यवहार्यो भवति किं नाम्ना प्राज्ञः इति नाम्ना एव व्यवहार्यो भवति अतः अन्यः
नामविशेषोऽपि नास्ति अन्यत् रूपविशेषमपि तदानीं तदवस्थायां नाम सुषुप्त्यवस्थायां सर्वथा न भवितुमर्हति आयता यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत्सुषुप्तं सुषुप्तस्थान एकीभूतप्रज्ञानघन एवानन्दमयो ज्ञानन्दभुक्तेदो मुखस्त्राद्यस्तृतीयपादः